नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं भारतीय वैज्ञानिकाः इत्यस्य विषयस्य द्वादशभागस्य विषये आलोचनां कुर्मः। अतः द्वादशभागस्य विषयस्य नाम भवति वैज्ञानिकः वृन्दः। तर्हि अयं तु विषयारम्भं कुर्मः। वृन्दः भारतस्य एकः महान् रसायनशास्त्री आसीत्। तस्य समयः 1000 ईशापूर्वे विक्रम संवत्सरे प्रायशः स्यात्। इत्थमेव अनुमीयते यत् वृन्दः माधवाचार्यात् परं चक्रपाणेः प्रागेव आसीत्। तद्विषये विस्तृतं किमपि तथ्यं नैव उपलभ्यते। वृन्दः औषधीय रसायनस्योपरि सिद्धयोग नाम्ना एकं ग्रंथम् अलिखत्। आयुर्वेद औषधेतिहासे स च ग्रंथः प्रसिद्धः वर्तते। अस्य पुस्तकस्य कारणात् वृन्दः वृन्दारकः इति उपाधिम् अलभत। पुस्तकेऽस्मिन् वृन्दः नानाप्रकाररोगाः रोगाणामुपचारः चिरयौवनं रोगे प्रयुज्यमानानां नैकेषां धातूनां मिश्रणादीनां विषये वर्णयामास। कालांतरे श्रीकंठदत्तेन यदा टीका कृता तदा वृन्दः इतोपि ख्यातिम् अवाप। अद्य एतावत्पर्यन्तं द्वादशभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः त्रयोदशभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।